వీర వెంకట సత్యనారాయణ రెడ్డి నామేయస్ మమ అనుకోండి ధర్మ ధర్మపత్న్య ప్రవీణనామ్యా మళ్ళీ మమా చెప్పండి కుమర్యా మహీపాల సౌభాగ్యవతి ప్రణతీనామ్యా సౌభాగ్యవతీ మమ మమకరీ వేదోక్త ఆయుష అభివృద్ధ్యం కన్యాదాన వివాహ శుభముహూర్త ఆరంభకాలే गणपति पूजा कलश पूजा वरुण पूजा भाषिक पूजा रक्षाबंधन पूजा चतुष्टंभ देवता पूजा नवग्रह पूजा मम कुमार यज्जीव सुवासिनी सिद्ध दीर्घ सौमंगल्य प्राप्त सिद्ध देवी परिपूर्ण అనుగ్రహ కృపా కటాక్ష సిత్యర్థం కళ్యాణ గౌరీ దేవి దేవి పూజాం కరిషే ను నువ్వు చెప్పకమ్మా గౌరీ పూజాం కరిషే ओम गण गणपतये महा 바라헤 ಗಣಪತಿಮಹಬಲ헤 ಕಪಿ ಕವಿನಮ ಭವಶ್ರಮ ಸ್ಮಮ ಜೇಷ್ಠಾಜಂ ಬ್ರಹ್ಮಣಾಂ ಬ್ರಹ್ಮಣಸ್ಪದ ಆನಶ್ರಣ್ವನೋ ದಿವಸ್ಯೇ ತದಾದನಂ ಮಹಾಗಣಪತಿಂ ಧ್ಯಾಯಾಮಿ ಆವಾಹಜಾಮಿ ಭುಮೇ ವರ್ಣಶ್ಚಿದೇಹಂ ಜಾಯರಯಾ ವಾಮಶಿರಾಜಕೇ ಕತ್ವಾಯಾಮಿ ಬ್ರಹ್ಮಣವಂದಮಾನ ಸದಾಶಾ పంచీర్తి సకల పుణ్య నదీ జానామి ప్రభతి గంగా పర్యంతం సమస్త పుణ్య నదీ జనా आवाहजामी आवाहजामी पूजाजामी चतुष्टंभ देवता नाम आवाहजामी स्थापजामी पूजाजामी आग्नेय जस्तंभ देवता मावाहजामी नैरुति स्तंभ देवता मावाहजामी वायु स्तंभ देवता मावाहजामी आदित्याज चसोमाज मंगलाज तालजा गुरु शुक्र नमः अस्तिन मंटपे आदित्यादि नमः ग्रह देवता नामावा

भगवती वन्दे जगन्मातरम् समेत प्रसन्न श्री कल्याणाद्भुतगात्राय कामितार्थप्रदाजिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् श्रीवेङ्कटेश्वर चरणौ चरणा। वेङ्कटेश समो देवो रामाय रामा भद्राजाय रामचन्द्राय नमे तसे रघुनाथायनाय नमाय सीताय अपतये नमः ऐषेहि सगितं सुरत्रमतले हये बेमहा मन्थपे मत्छेपुत्र पकम आचार्यने मणिमजे वीराचने सुस्थितं अक्रेवा चजति प्रभञ्जनासुते तत्त्वं निरीक्ष्य परम् व्याख्यान्तम् भरतादिभिः परिवृतम् रामं भजे श्यावणम् सीतालक्ष्मण भरतशत्रुघ्न हणोमत्समेत श्रीरामचन्द्रस्वामिनम् आवाहयामि श्रीरामचन्द्रश्रुतपादिजातः समस्तरकल्याणगुणाभिरामः सीतामुखाम्बोरुहचरीकः निरन्तरम् मङ्गलमातम ॐ गुरुब्रह्म गुरुरुविष्टुर्गुरुदेवो गुरु महेश्वरः गुरुः साक्षात् ब्रह्मा तस्मै श्री गुरवे नमः छाईश्वराय विद्महे श्रीय धीमहि ध्यानमूलम् गुरोनूर्ति மோம் பூஜா மோங்கமோ சத் சாய்மணே நம ஆஹ ஜா சேவா ஆதி சங்கர ஜுருவேரி ஜுருதேவ காஞ்சி காமகோட்டி ஜகத் குருதேவ सद्गुरुदेवतानाम् राघवेन्द्रसद्गुरुदेवतानाम् साई सद्गुरूणाम् सर्वे मत सद्गुरुदेवतानाम् आवाहयामि तापयामि पूजयामि गौरी सुना गौरीध्यानम् करिष्ये

अतिदुरितात्यक्तिः गेध्य अध्वरेषु पान्थाग्ने तनुवम् विप्रजस्वास्वभ्यन्त सौभगमायजस्वयजो निषिक्तम् तमे श्रीकृष्णरण सञ्चरे मासमभि संवस नो वैष्णवी लोक इहमादजन्ता विद्महे कन्याकुमारि धीमहे नो दुर्गिः प्रचोदयादे गौरी मायस लीला नित्ये गपते विभदेशा चतुष्पदे अष्टपते नमपतेषः चक्षर परमेव्यो महागणपत्यादि आराधित सकल देवताभ्यो नमः एते गन्धाक्षतधूपदीपः सर्वोपचारास्तालङ्का दशाङ्गम् गु गुलोपेतम् सुगन्धम् जल मनोहरम् आग्रेजः सर्वदेवाना धूपोऽयम्

सौभाग्य लाभं देहि मे कल्याण ह्रीं श्री श्रीमात्रे नमः। कल्याण गौरी समस्तोपचारा समर्पयामी ुहत्सावक्षत्रभृद्वृह्मवृष्णिनौ त्रिस्त्वभोज सुभितमुग्रवीणम् इन्द्रस्तो मेन तिजा जझा प्रतिष्ठि प्रतिष्ठिजारज्ज्ज्वारज्ज्वाज प्रतिष्ठि प्रतिष्ठिजारज्ज्वा प्रतिष्ठि प्रती दिष्य जजारज्ज्ज्ज्वाजा जज्ज्वाज्वाजा जज्ज्वा रज्वा तमामुत्तमागं रज्ज्वरज्वा तमाङ्गामुत्तमागं रज्ज्वा रज्वो तमाङ्गा उत्तमा गङ्गामुत्तमामुत्तमाङ्गा भजे धाजेत् गामुत्तमा उत्तमाङ्गा भाजे उत्तमा विद्युजे तमा गाजे धाजेत् गा माजेत्ता गा माजेत्ता गा माजेत्ता आजेत्ता गा माजे धाजेत्ताम् भ्रातुम् व्याज भ्रातुम् व्याजताजे धाजेत्ताम् भ्रातुम् ताम् भ्रातुम् వివాహ మంచు మోహన్ బాబు గారు సతీమణి దేవి గారు దంపతులు తమ కోడల్ని ఆశీర్వదించబడినటువంటి సుముహూర్త సమయంలో మధుబర్కం పట్టు చీర తలంప్రాలు పట్టు చీరా సౌభాగ్యం